नमो नमः। सर्वेषां स्वागतम् अस्ति। इदानीम् अहम् एकां कथां श्रावयामि। कथायाः नाम अस्ति लोभस्य परिणामः। शृण्वन्तु एतां कथाम्। गोपालः कश्चन कृषकः अस्ति। एकदा प्रभुकृपया सः एकां कुक्कुटीं प्राप्नोति, या प्रतिदिनम् एकं सुवर्णस्य अण्डं ददाति स्म। तानि अण्डानि विक्रीय गोपालः बहुधनं प्राप्नोति। एकदा तस्य मनसि कल्पना आगता, एषा कुक्कुटी प्रतिदिनं केवलम् एकं सुवर्णस्य अण्डं ददाति, किन्तु तस्याः उदरे तु बहूनि अण्डानि सन्ति खलु। एकस्मिन् दिने सर्वाणि अण्डानि विक्रीय प्रचुरं धनं प्राप्नोमि इति। एवं विचिन्त्य सः छुरिकाम् आनयति, कुक्कुट्याः उदरं कर्तयति, किन्तु उदरे एकमपि सुवर्णाण्डं न भवति। यत् हस्ते प्रतिदिनं सुवर्णस्य अण्डम् आगच्छति स्म, तदपि इदानीं नष्टम् अभवत्। सः अतीव दुःखितः भवति, विलापं करोति च। अतः लोभं नैव करणीयम्। यदि भवद्भ्यः एतत् चलच्चित्रम् अरोचत् तर्हि कृपया लैक्, शेर्, सब्स्क्रैब् च कुर्वन्तु इति मम प्रार्थना। धन्यवादः।